वयं तु कृतनिर्धाराः वयं तु कृतनिर्धाराः वयं तु कृतनिर्धाराः वयं तु कृतनिर्धाराः वयं तु कृतनिर्धाराः। यथा भगीरथः पवित्रां गंगां आनीतवान् स्वर्गलोकतः भूलोकपर्यन्तं भूलोकतः पाताललोकपर्यन्तं तद्वदेव वयमपि सुरवाणीं जनवाणीं कर्तुं वयमपि यतामहे इत्येव अस्माकम् आशयः। तद् नाटकं प्रति गच्छामः। दूतवाक्यमिति उपरितनं प्राचीनरूपकविभागः इति किमपि नास्ति, रूपकं नाटकम् इत्येव। महाकविः भासः इति। महाकविः भासः। दूतवाक्यं, दूतस्य वाक्यं दूतवाक्यं सामान्यविषयः। दूतस्य वाक्यं दूतवाक्यम् इति। कः दूतः इति तु अनन्तरं तत्र कथायाम् आगच्छत्येव। तत्र श्रीकृष्णः सन्देशं स्वीकृत्य आगतवान्। श्रीकृष्णस्य दूतस्य श्रीकृष्णस्य वाक्यं नाम सन्देशः। कविपरिचयः पठामः। काव्येषु नाटकं रम्यं नाटकान्तं हि साहित्यम् इत्यादि वचनानि नाटकरचनायाः रामणीयकं साहित्यप्रक्रियासु सर्वोत्कृष्टत्वं च समुद्घोषयन्ति। प्रपञ्चसाहित्ये संस्कृतरूपकाणां विशिष्टं स्थानं वर्तते। संस्कृतनाटकप्रपञ्चे प्रथितयशाः महाकविः भासः आद्यत्वम् आवहति। कालिदासादयो महाकवयः भासस्य नाट्यकलया अतिमात्रं प्रभाविताः अभूवन्। तथा च कालिदासः स्वीयनाटकस्य मालविकाग्निमित्रस्य प्रस्तावनायां भासस्य नाटकरचनासमुत्कर्षम् उद्भासयन् स्वयमेव आह। प्रथितयशसां भाससौमिल्लकविपुत्रादीनां प्रबन्धान् अतिक्रम्य वर्तमानकवेः कालिदासस्य कृतौ कथं बहुमानः इति। काव्येषु नाटकं रम्यम् अत्यन्तप्रसिद्धा सूक्तिः वर्तते, श्लोकः वर्तते। काव्येषु नाटकं रम्यं नाटकेषु शकुन्तला तत्रापि च चतुर्थोऽङ्कः तत्र श्लोकचतुष्टयम् इति तत्र वर्तते। अभिज्ञानशाकुन्तलम् इति नाटकं, नाटकेऽपि चतुर्थाङ्के 4 श्लोकाः वर्तन्ते। ते अत्यन्तं प्रसिद्धाः इति। 4 श्लोकाः कण्वमहर्षिणा तत्र उक्ताः श्लोकाः। शकुन्तलां पत्युः गृहं प्रति प्रेषणसमये यान् श्लोकान् वदति तदेव तत्र श्लोकचतुष्टयं। कुत्र स्थं? चतुर्थाङ्के। कुत्र? अभिज्ञानशाकुन्तले। अभिज्ञानशाकुन्तलनाटकम् अत्यन्तरमणीयकं प्रसिद्धं च वर्तते। जर्मनी देशे विद्यमान गेटे इति पण्डितः गृहे उपविश्य सामान्यवस्त्रं धृत्वा, एकं लघु शार्ट् इति वदामः, तत् धृत्वा पठन् आसीत्। अथवा वस्त्रं कथमस्ति इत्यपि न दृष्टवान्, पठन् आसीत् अभिज्ञानशाकुन्तलं। तस्य सौन्दर्यं रामणीयकतां च दृष्ट्वा विस्मितः आनन्देन परवशः भूत्वा वीथीषु गत्वा नाट्यं कृतवान् इति अस्मदीयः। जर्मनी देशे प्रसिद्धपण्डितः गेटे इति। तादृशस्य नाटकस्य विषये कथयन् काव्येषु नाटकं रम्यम्। अतः नाटकं कीदृशम् इत्युक्ते नाटकम् अत्यन्तं रमणीयं भवति। काव्यं पठामः, पठनेन आनन्दः जायते। शारीरकश्रमः, शारीरकानन्दः जायते, भौतिकानन्दः जायते, मानसिकानन्दः जायते। परन्तु यदा वयं वेदिकायां प्रदर्शनयोग्यं नाटकं पश्यामः तदा इतोपि आनन्दः वर्तते, इतोपि आनन्दः वर्तते। यः कोऽपि यं कमपि उद्दिश्य वदति तत् श्रोतुं केवलं पठनमात्रेण आनन्दः भिन्नः, परन्तु दर्शनमात्रेण इतोपि आनन्दः भवति। अतएव काव्येषु नाटकं रम्यम् इति। हे स्वामी आगच्छतु इति कथनीयं। हे स्वामी आगच्छतु इति उक्तवान्, अथवा अल्लूरि सीतारामराजः अथवा शिवाजी महाराजः औरङ्गजेबम् एवं कृतवान् इति कथनेन प्रयोजनं नास्ति, तत्र पठामः तावदेव। परन्तु यदा साक्षात् तत्र औरङ्गजेबः तत्र उपविष्टवान् अस्ति सभायां, शिवाजी महाराजः स्वपित्रा सह प्रविष्टवान् अस्ति। शिवाजिनः पिता शाहजी भोंसले तत्र नमस्कारं कृतवान्, प्रणामं कृतवान् नम्य।
पुत्रम् उक्तवान् इति पठामः, परन्तु तदपेक्षया वेदिकायां दृश्यते औरङ्गजेबः तत्र उन्नत आसने उपविष्टवान् अस्ति। शहाजी भोन्स्ले प्रणामं कुर्वन् पुत्रं वदति, हे भवानपि करोतु इति। तदा शिवाजी वदति, किमर्थम् एतस्मै अहं प्रणामं करोमि, एषः मम पिता नास्ति, मम गुरुः नास्ति, कोऽपि नास्ति, सः विदेशीयः, अस्माकं देशस्य उपरि आक्रमणं कृतवान्, उदाहरणतया वदन्नस्मि। एतत् पठनमात्रेण आनन्दः भिन्नः, परन्तु इतोपि आनन्दः, इतोपि हृद्गतं कदा भवति इत्युक्ते दर्शनेन भवति। अत एव काव्येषु नाटकं रम्यं, रम्यं नाम सौन्दर्यं, बहु रमणीयमिति। नाटकान्तं हि साहित्यं, साहित्यं नाम लिटरेचर्, वाङ्मयम् इति वदामः। वाङ्मये गद्यं भवति, पद्यं भवति, गीतं भवति, गेयं भवति, अन्य बहुविधप्रक्रियाः भवन्ति। तर्हि आन्तं किं? साहित्यस्य पराकाष्ठां द्रष्टव्यं मया। तर्हि किं साहित्यस्य अन्तिमं किं भवति इत्युक्ते नाटकम्। अतः नाटकान्तं हि साहित्यम् इत्यादीनि वचनानि नाटकरचनायाः, अत एव बहवः कवयः प्रेरिताः एतेन वाक्येन। रामणीयकं साहित्यप्रक्रियासु सर्वोत्कृष्टत्वं च समुद्घोषयन्ति। साहित्यप्रक्रियाः वर्तन्ते, अहम् उक्तवान् खलु, लघुगीतं भवति, इदानीम् अवनितलं पुनरवति इति गीतं गीतवन्तः वयम्, अथवा एका सूक्तिः भवति, गेयं भवति, पद्यं भवति, गद्यं भवति। पूर्वतनसत्रे गद्यं श्रुतवन्तः बाणमहाकवेः, अथवा एक दण्डिमहाकवेः अस्ति, तथा भट्टनारायणस्य वर्तते। एवं बहुविधगद्यरूपेण आनन्दं प्रकटितवन्तः, पद्यरूपेण प्रकटितवन्तः। तद्वयमपि वयं दृष्टवन्तः, तत्र श्रुतवन्तः, अनुभूतवन्तः। तर्हि साहित्यप्रक्रियायां सर्वोत्कृष्टत्वं किम् अस्ति? नाटकम् अस्ति। अवगतं वा? नाटकं साहित्यप्रक्रियायां गीतगेय पद्यगद्य इत्यादिकम् उक्तवन्तः खलु, अन्ते नाटकरूपेणैव साधनं भवति। प्रपञ्चसाहित्ये संस्कृतरूपकाणाम् अतीव विशिष्टं स्थानं वर्तते। विवरणस्य आवश्यकता नास्ति। साहित्यं तु सर्वविधभाषासु भवति, परन्तु अत्यन्तप्राचीना भाषा, बह्वीनां भाषाणां जननी अस्ति। तादृशसंस्कृतभाषायाः रूपकाणि सन्ति, नाटकानि सन्ति, तेषां विशिष्टं स्थानं वर्तते। विशिष्टं नाम अत्यद्भुतं स्थानं। सामान्यं विशिष्टश्रेणी इति वदामः, विशिष्टश्रेणी, द्वितीयश्रेणी, प्रथमश्रेणी इति वदामः। डिस्टिङ्क्षन् लभ्यते चेत् विशिष्टश्रेणी इति वदामः। अस्माकम् अद्यतनसभां प्रति विशिष्ट अतिथिः आगतः इति वदामः, विशिष्टं स्थानं संस्कृतनाटकप्रपञ्चे। तर्हि अस्मिन् नाटकप्रपञ्चमिति अस्ति। कारणम् एकं नाटकं नास्ति, नाटकत्रयं नास्ति, बहूनि नाटकानि सन्ति। तर्हि एकः नाटकप्रपञ्चमस्ति। एतस्य नाटकप्रपञ्चस्य आद्यं स्थानं कः तत्र आवहति इत्युक्ते भासमहाकविः। आश्चर्यं जनयति। संस्कृतभाषायाः श्रवणमात्रेणैव अस्माकं न केवलं भारतीयानाम् अपि तु विश्वे सर्वेषां मनसि अथवा मुखे कस्य नाम आगच्छति? प्रप्रथमं कालिदासः। तर्हि कथं भासः आद्यत्वं भवति इत्युक्ते तस्य विषयः अनन्तरं वाक्ये वदति। कालिदासादय संस्कृतनाटकप्रपञ्चे प्रथितयशाः, यशः नाम कीर्तिः, फेम्। महाकविः भासः नाम प्रसिद्धिं गतः, तस्य यशः बहुत्र गतं, प्रपञ्चे सर्वत्र गतमस्ति। तादृशस्य भासस्य स्थानं संस्कृतनाटकप्रपञ्चे आदिमस्थानं, प्रथमस्थानं आवहति। कालिदासादयो महाकवयः भासस्य नाट्यकलया अतिमात्रं प्रभाविताः अभूवन्। इतः पूर्वमेव वयं चिन्तितवन्तः, कालिदासः बहु प्रसिद्धः अस्ति। यदि कश्चन संस्कृतभाषा श्रवणं भवति, यदि कस्यापि श्रवणं संस्कृतभाषा इति भवति, तर्हि कालिदासस्य स्मरणमायाति। कालिदासस्य अभिज्ञानशाकुन्तला नाटकस्य कीदृशं स्थानम् इति वयम् इतः पूर्वमेव चिन्तितवन्तः। तर्हि कालिदासादीनां महाकवीनामपि भासस्य प्रभावः वर्तते, महान् प्रभावः, तत्र असामान्यप्रभावः। तथा च तत्रापि प्रमाणम् आवश्यकं, केवलं कथनमात्रेण प्रयोजनं नास्ति। एतेन विषयद्वयम्, एकं तु कालिदासादीनां कवीनाम् अपेक्षया भासः
भासः पूर्वतनः इति। अनन्तरं कालिदासस्य नाटकत्रयं काव्यचतुष्टयं, खण्डकाव्यद्वयं, महाकाव्यद्वयं, रूपकचतुष्टयं। जानीमः वयं ऋतुसंहारनामक, मेघसन्देशनामक खण्डकाव्यद्वयं, कुमारसम्भव रघुवंशनामक महाकाव्यद्वयं, अभिज्ञानशाकुन्तल मालविकाग्निमित्र विक्रमोर्वशीय नामक रूपकत्रयम् आहत्य 7 कृतयः बहु प्रसिद्धाः। इतोपि स्तोत्राणि सन्ति। गतसत्रे चेटी भवन् किल इति उक्तं, तद् माणिक्यवीणामुपलालयन्ति चतुर्भुजे चन्द्रकला, एतादृश स्तोत्राणि बहूनि सन्ति, श्लोकाः बहवः सन्ति। परन्तु एते 7 नाटकानि वा अथवा काव्यानि वा अत्यन्तं प्रसिद्धानि। तेषु विद्यमान मालविकाग्निमित्र नाटक प्रस्तावनसमये, प्रस्तावनायां कालिदासः लिखति एवं, तथा च कालिदासः स्वीय नाटकस्य मालविकाग्निमित्रम् इत्यस्य प्रस्तावनायां भासस्य नाटक रचना समुत्कर्षम् उद्भासयन् स्वयमेव आह। मालविकाग्निमित्र रचना संदर्भे प्रस्तावनायां सः वदति एवं, प्रथित यशसां भास सौमिल्ल कविपुत्रादीनां प्रबन्धान् अतिक्रम्य वर्तमान कवेः कालिदासस्य कृतौ कथं बहुमानः इति। नाम तत्र प्रथित यशसां, प्रसिद्धि अत्यन्त प्रसिद्धिं प्राप्तवन्तः कवयः सन्ति। तेषु प्रथमनाम भासा इति उक्तवान्, भासस्य नाम अस्ति। तदनन्तरं सौमिल्ल इति अस्ति, कविपुत्रः इति अस्ति, इत्यादीनां प्रबन्धान्, नाम भासेन रचितनाटकानि सन्ति, सौमिल्येन कृत काव्यानि सन्ति अथवा नाटकानि सन्ति, कविपुत्रेण लिखित नाटकानि सन्ति। तान् अतिरिच्य, अतिक्रम्य, तान् अविगणय्य वर्तमानकवेः, वर्तमान प्रेजेंट, वर्तमानकविः कः? कालिदासः। वर्तमानकवेः कालिदासस्य कृतौ, कालिदासस्य नाटके अथवा काव्ये कथं गौरवं लभ्यते? आश्चर्यं भवति। कविकुलगुरुः दीपशिखा कालिदासः रघुवंशमहाकाव्यलेखनसन्दर्भे 3. श्लोके 4. श्लोके च किं वदति? अथवा 2. श्लोके, क्वसूर्यप्रभवो वंशः क्वचाल्पविषयामतिः तितीर्षुर्दुस्तरं मोहादुडुपेनास्मि सागरम् इति वदति। अद्भुत सूर्यवंशे उत्पन्नानां राज्ञां जीवनचरितं कुत्र? अल्पमतिज्ञः अहं कुत्र? तादृशस्य मम प्रयत्नः कथम् इति सः वदति। 3. श्लोकेऽपि विनयं प्रदर्शयति। मन्दः कवियशः प्रार्थी गमिष्याम्यपहास्यतां प्रांशुलभ्ये फले लोभादुद्बाहुरिव वामनः। फलवृक्षः एकः अस्ति, एकः प्रांशु नाम दीर्घः कश्चन हस्तम् उत्थाप्य फलं स्वीकर्तुं शक्नोति, परन्तु अत्यन्तं लघु वामनः कश्चन हस्तम् उपरि कृत्वा एवं एवं करोति चेत् जनाः परिहासं कुर्वन्ति। तद्वदेव मम कार्यमपि अस्ति। वाल्मीकिव्यासादयः कवयः यां कीर्तिं प्राप्तवन्तः, तां कीर्तिम् अहं प्राप्तुम् इच्छामि। तत् कथमस्ति इत्युक्ते एतदेव। कथं विनयं प्रकटितवान्। न केवलं तद् 4. श्लोकमपि कालिदासस्य स्मरणं विना कथं वा अग्रे गच्छामः। भासः तु अस्ति एव, तत्तु दिनद्वयं पठामः, परन्तु एतस्य वर्तते। अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिभिः मणौ वज्रसमुत्कीर्णे सूत्रस्येवास्ति मे गतिः इति वदति। अस्मिन् प्रकोष्ठे अस्माकम् आगमनं कथमभवत्? सुलभं वा कष्टं वा? सुलभम् आसीत्। इतः आगन्तुं शक्नुमः वा? भित्तिः अस्ति, गवाक्षः अस्ति, भित्तिः अस्ति, आगन्तुं भित्त्वा आगन्तुं न शक्नुमः। परन्तु कवाटः अस्ति, द्वारमस्ति इति कारणेन वयम् आगतवन्तः। तथैव मम स्थितिः कथम् इत्युक्ते, एतत् मम धैर्येण, अहङ्कारेण, गर्वेण न उक्तवान् सः, विनयेन उक्तवान्। वाल्मीकिव्यासादयः वाक् द्वारं स्थापितवन्तः, रामायणं रचितवान् सः, रामायणकथाम् उक्तवान्, वाक् द्वारम् अस्ति, अतः अहं सुलभतया अन्तः रघुवंशकाव्यं लिखितवान्। तत् कथमित्युक्ते, सामान्यतया अत्र प्रायशः वज्रं जानाति, मणिहारं भवति, नाम सूत्रं भवति। सूत्रं वयं किं कुर्मः? मणिहारं नाम
मणेः तत्र किं करणीयं रन्ध्रं करणीयं मणेः रन्ध्रं विना रन्ध्रं सूत्रं कथं गच्छति रन्ध्रं विना मणिः दीयते सूत्रं स्थापयितुं शक्यते वा तत् कष्टं परन्तु इदानीं मम कार्यं कथम् इत्युक्ते पूर्वतनकवयः द्वारं स्थापितवन्तः अहं गच्छामि तदेव रन्ध्रसहितमणौ सूत्रं यथा सुलभतया गच्छति तद्वत् मम कार्यमस्ति कथं विनयः पश्यन्तु कीदृशत्यागमय जीवनं तेषां पुरातन प्राचीन कवीनां जीवनम् अत्यन्त तदर्थम् अस्माभिः पठनीयम् अत्र विद्यमान एकं तत्र नाटकं पठित्वा नाटकान्त स्थितां कथां ज्ञात्वा गमने प्रयोजनं नास्ति ज्ञानेन प्रयोजनं नास्ति कीदृशाः कवयः एकैकस्य कवेः जीवनं वयं पश्यामः किमपि न लभ्यते केवलं रघुवंशमहाकाव्यं कालिदासः इत्येव ऊहा कुर्वन्ति प्राचीन विद्वांसः मेघसन्देशे अमुक मेघसन्देशकाव्ये सः उज्जयिनीनगरस्य वर्णनं कृतवान् इति कारणतया उज्जयिनीनगरे जन्म प्राप्तवान् इति अहमपि आनन्देन वदामि मम आन्ध्रप्रदेशीयः इति अन्यः कश्चन तमिळ्नाडुप्रान्तीयः वदति वक्तुं न शक्नुमः ते अस्मदि इदानीन्तनकाले लघुपुस्तकं लिखित्वा पुस्तके पृष्ठभागे 10 पृष्ठात्मकं पुस्तकं पृष्ठभागे तस्य चित्रं तस्य नाम पितुः नाम मातुः नाम विद्याभ्यास उन्नतविद्याभ्यास एवं कापीराइट पेटेंट राइट एवं कुत्र वाल्मीकेः कथा कुत्र व्यासस्य विषये कालिदासस्य विषये भासस्य विषये बाणस्य विषये कुत्रापि नास्ति तादृशत्यागमय जीवनं वयं पठामः तैः रचितानि पुस्तकानि अतः तादृशस्य कालिदासस्य मनसि अपि किमस्ति मालविकाग्निमित्रमिति नाटकरचनायां प्रस्तावनायां वदति सः प्रथितयशसां प्रथित नाम प्रसिद्धिकीर्तिं प्राप्तवतां भासा सौमिल्ल कविपुत्र आदीनां त्रयाणां नामानि उक्तवान् त्रिषु प्रथमनाम कस्य अस्ति भासस्य अस्ति एतेषां कवीनां प्रबन्धान् नाम कृतीन् अथवा ग्रन्थान् अतिक्रम्य नाम नदी अस्ति अतिक्रम्य अतिरिच्य वर्तमानकवेः नाम इदानीम् अहं मालविकाग्निमित्रकाव्यं नाटकं लिखामि खलु वर्तमानकवेः कालिदासस्य कृतौ रचनायां कथं बहुमानः अतः गौरवं तेषामेव इति कालिदासः वदति एतेन ज्ञायते कालिदासादपि पूर्ववर्णः इति सौमिल्यः कः सौमिल्यः अपि एकः कविः इति किञ्चित् अनन्तरं चिन्तनीयम् अतिक्रम्य नाम नदी अस्ति नदी एतत् एषा नदी अस्ति भवान् अत्र अस्ति नदीम् अतिक्रम्य इति तर्हि भासस्य समयः एतदेव न इतोपि बहु वक्तुं शक्यते अर्थशास्त्ररचनायाम् एतदत्र नास्ति परन्तु कौटिल्यः इति जानीमः वयं क्रिस्तपूर्वप्रथमशताब्दे आसीत् चतुर्थशताब्दे कौटिल्यः अर्थशास्त्रलेखनसमये सः अपि एतस्य उल्लेखं कृतवान् भासस्य उल्लेखनं भासेन विरचित नाटकेषु विद्यमान एकं श्लोकं तत्र उक्तवान् आसीत् तेन ज्ञायते तत्र कथं एतेषां सर्वेषाम् अपेक्षया तत्र भासः अत्यन्तप्राचीनः इति वक्तुं शक्नुमः बाणभट्टः इति कविः अस्ति कादम्बरी इति पूर्वमहं किञ्चित् उक्तवान् खलु तदा सूत्रधारकृतारम्भैः नाटकैः बहुभूमिकैः सपताकैर्यशोलेभे भासो देवकुलैरिव इति एवं 15-16 जनाः तत्र लिखित राजशेखरः वदति भासनाटकचक्रेऽपि छेकैः क्षिप्ते परीक्षितुं स्वप्नवासवदत्तस्य दाहको भून्नपावकः इति एवं बहुविधजनाः स्वस्वकृतिषु स्वस्वकाव्येषु अथवा नाटकेषु पुस्तकेषु भासस्य नाम उल्लेखनं कृतवन्तः तस्य नाम कथम् उल्लेखः भवति यदि कालिदास अनन्तरं भासः चेत् कालिदासः भासस्य नाम लेखनं करोति वा नास्ति अतः सर्वेषां कवीनाम् उदाहरणतः कालिदासस्यापि अपेक्षया भासः अत्यन्तं प्राचीनः इत्येव वयं वक्तुं शक्नुमः अन्येषां प्राचीनभारतीयमहाकवीनामिव भासमहाकवेरपि कालनिर्णयः न सुकरः दुष्करः सुकरः नाम तादृशसरणं नास्ति कारणम् इतः पूर्वमेव वयं चिन्तितवन्तः
केषामपि कवीनां जीवनविषयः नास्ति पिता कः माता कः जन्मस्थानं कुत्र एतादृशं प्राचीन भारतीयमहाकवीनाम् इव तेषामिव भासमहाकवेरपि कालनिर्णयः कस्मिन् काले उत्पन्नः तत् वक्तुं न शक्नुमः। परन्तु महाकविना कालिदासेन मालविकाग्निमित्रस्य प्रस्तावनायां पुनः तदेव उच्यते। पूर्वनाटककाराणां नामसङ्कीर्तनावसरे भासस्य नाम्नः आदौ समुल्लिखितत्वात् तस्य कालिदासपूर्वभावत्वं सुदृढं निरूपयितुं शक्यते। सामान्यतया अस्माकं कश्चन सम्प्रदायः अस्ति। मम नाम रमणमूर्तिः इत्यस्य अपेक्षया अहं वेङ्कटकृष्णमहोदयस्य पुत्रः इति वदामः, अथवा सङ्कल्पः उच्यते, गोत्रनामादिकम् उच्यते, ऋषीणां नामानि वदामः, वासिष्ठमैत्रावण्यकौण्डिन्यत्रयार्षेयप्रवरान्वितकौण्डिन्यसगोत्रः आश्वलायनसूत्रः ऋक्शाकाध्यायी वेङ्कटरमणमूर्तिशर्मा अहम्भवविवादे इति वदामः। साक्षात् किञ्चित् कालानन्तरं पुनः किञ्चित् परिवर्तनम् आगतम्। अस्माकं नाम कथं नमस्कारः मां रमणमूर्तिः इति वदन्ति इति वदामः। जानन्ति वा तत् शृण्वन्तः? मम नाम रमणमूर्तिः इति सम्भाषणशिबिरे तु वयं वदामः, परन्तु मां रमणमूर्तिः इति वदन्ति तत् अस्माकं अन्य प्रादेशिकभाषायामपि एवं प्रथा वर्तते। अतः ये कालिदासमहाकविः नाटकरचनायां पूर्वनाटककर्तारः सन्ति तेषां स्मरणं कृतवान्। यथा रघुवंशविषयः उक्तवान् खलु, अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिभिः, पूर्वसूरयः के? सूरी नाम पंडितः इति, वाल्मीकिव्यासादयः इति। नाम अत्र स्थितः कालिदासः पूर्वतनपण्डितानां कवीनां स्मरणं कृतवान्। एवमेव कालिदासः अपि स्वनाटकरचनायां मालविकाग्निमित्ररचनासमये पूर्वनाटककर्तारः के तत्र नाम प्रथममस्ति भासस्य उल्लेखं कृतवान्। पूर्वनाटककाराणां नामसङ्कीर्तनावसरे भासस्य नाम्नः आदौ समुल्लिखितत्वात् भासस्य नाम आदौ प्रथमम् उल्लेखं कृतवान् तस्य। अतः अस्माभिः किं ज्ञायते? कालिदासस्य अपेक्षया भासः कालिदासपूर्वभावत्वं सुदृढं निरूपयितुं शक्यते। कालिदासस्य उपरि विश्वासः अस्ति वा न वा अस्माकं? कालिदासस्य कृतीनां विषये विश्वासः अस्ति वा न वा? तर्हि कालिदासः स्वयं वदति, भासस्य विषये स्वयं वदति, राजशेखरः वदति, बाणभट्टः वदति, अन्ये कवयः वदन्ति, प्राकृतभाषायामपि कश्चन कविः वदति। एवं भासस्य उल्लेखं कृतवान्। क्रीस्तोः प्राक् चतुर्थशताब्दीजातेन कौटिल्येन कृतं भासविरचितश्लोकस्य समुद्धरणं भासस्य कौटिल्यादपि पूर्ववर्तित्वं सुभृशं प्रमाणयति। जानीमः अत्यन्तप्रसिद्धः विष्णुगुप्तनामधेयः कुटिलशास्त्रं रचितवान् इति कौटिल्यः, चणकस्य पुत्रः चाणक्यः इति यः अस्ति अर्थशास्त्रं रचितवान्। तर्हि क्रीस्तोः प्राक्, क्रीस्तोः अनन्तरं प्राक् क्षम्यतां, क्रीस्तोः प्राक् चतुर्थशताब्दीजातेन, चतुर्थशताब्दे जन्म कृतवान्, कौटिल्येन, कौटिल्यमहाकविना कृतं भासविरचितश्लोकस्य समुद्धरणं। सः अपि किं कृतवान्? अर्थशास्त्रे कुत्रापि भासस्य श्लोकस्य उल्लेखनं कृतवान्। एतेन किं ज्ञायते? भासस्य कौटिल्यादपि पूर्ववर्तित्वं सुभृशं प्रमाणयति। अवगतं? तथा कालिदासादपि पूर्वतः, कौटिल्यादपि पूर्वतः। तथा च महाकविः भासः क्रीस्तोः पूर्वं प्रथमशताब्द्याः प्राक्तनः इति विद्वांसः अभिप्रयन्ति। इतोपि विस्तरेण गत्वा इतोपि बहवः उल्लेखं कृतवन्तः। एतेन ज्ञायते यत् भासः क्रीस्तोः प्राक् पूर्वं प्रथमशताब्द्याः प्राक्तनः, प्रथमशताब्देः पूर्वतनः एव इति अस्माकं पण्डिताः विद्वांसः अभिप्रयन्ति। भासस्य जीवनमधिकृत्य प्रमाणं किञ्चिदपि न लभ्यते, किञ्चिदपि न लभ्यते। सर्वत्र सर्वकवीनां विषये वयम् ऊहां कर्तुं शक्नुमः। अमुककाव्ये, अमुकनाटके, अमुकपुस्तके एवम् उक्तवान्, एतस्य विषये बहु अधिकं लिखितवान्।
इदानीम् उदाहरणतया अत्र विद्यमानाः वयं चिकागो नगरस्य बहु अधिकं लिखामः इति चिन्तयतु कस्मिन्नपि पुस्तके अस्माकं डेट् आफ् बर्त् न दद्मः बर्त् प्लेस् न दद्मः परन्तु एकं पुस्तकं लिखामः पुस्तके चिकागो नगरस्य विषयान् लिखामः तर्हि ये पठन्ति पठितॄणां मनसि का भावना जायते प्रायशः मे बी he belongs to इति चिन्तनं भवति कारणं किम् लण्डन् विषये कथं वा लिखति सामान्यतः लण्डन् नगरे एवम् अस्ति इति द्वित्रवाक्यानि लेखितुं शक्नोति परन्तु अत्र भवान् अटति जीवनं यापयति अत्र विद्यमान वस्तूनां विषये व्यवहारविषये जनानां विषये भौगोलिकपरिस्थितीनां विषये यदा भवान् लिखति तदा जनानां मनसि किं भवति पठितॄणां मनसि एषः कदाचित् अत्र स्तः एव इति अतः एवमेव कालनिर्णयः अपि संस्कृतभारतीविषये मम पितामहः लेखितुं न शक्नोति मम पितामहः शतवर्षेभ्यः पूर्वं दिवङ्गतः सः कथं वा संस्कृतभारतीविषये लिखति मम पिता इदमिदानीं 2010 2010 वर्षे दिवङ्गतः सः लेखितुं शक्नोति अहं साक्षात् विदेशेषु संस्कृतव्याप्तिविषये लिखामि नाम तेन किं ज्ञायते यद्यपि मम डेट् आफ् बर्त् तत्र जन्मतिथिः न ज्ञायते चेत् तथापि पुस्तकम् एषः संस्कृतभारतीविषये अधिकं लिखति अतः प्रायशः एषः 2000तः 2050 मध्ये जन्म प्राप्तवान् स्यात् इति वदामः अतः लिखितविषयानुगुणं सन्दर्भानुगुणं प्रदेशानुगुणं कालानुगुणं जनाः तत्र किं वदन्ति चरित्रकाराः इतिहासकाराः निर्णयं कुर्वन्ति निर्णयमपि इति वक्तुं न शक्नुमः प्रायशः एषः अमुक तदेव ऊहां कुर्वन्ति अमुकदेशे जन्म प्राप्तवान् अस्मिन् समये जन्म प्राप्तवान् स्यात् इति परन्तु केषाञ्चित् विपश्चितां विमर्शकाणां विचारानुसारं तर्क्यते यत् भासः धर्माभिमानी वैदिकाचारसम्पन्नः प्रकृतिपरिशीलनदक्षः मनस्तत्त्वाभिज्ञश्च विराजत कुटुम्बव्यवस्थायाम् अस्य समादरः अविद्यत महाकवेरस्य नाटकेषु भरतवाक्यानुसारेण भासस्य राष्ट्रीयभावना स्पष्टं प्रतीयते केषाञ्चन आधुनिकविमर्शकाराः सन्ति तेषां विचार अभिप्रायानुसारम् ऊहितुं शक्यते यत् धर्मस्य उपरि बहु अभिमानः अस्ति धर्मस्य उपरि अभिमानः नाम सपदि विवेकानन्दस्य समीपं गच्छामि कारणं शिकागो सदृश पवित्रस्थले पदं निक्षिप्य आदौ विवेकानन्दस्य यत्र विवेकानन्दः सम्यक् तत्र भारतीयसंस्कृतेः विषये उक्तवान् तादृशस्य प्रदेशे स्थित्वा तस्य स्मरणं किमर्थं वा नायाति मम मनसि अतः नरेन्द्रः इति तस्य पूर्वनाम अस्ति बाल्यकाले मात्रा सह पुराणप्रवचनार्थं गच्छति स्म पुराणप्रवचनकर्ता तस्मिन् दिने आञ्जनेयस्य विषये कथां वदति स्म हनुमतः विषये तर्हि हनुमान् रामभक्तः अस्ति हनुमतः कदलीवनम् इत्युक्ते बहु अत्यन्तरुचिः अस्ति सः सर्वदा कदलीवने एव निवसति इति वदन् आसीत् बालकस्य मनसि तत्र जिज्ञासा समुत्पन्ना पुराणप्रवचनं समाप्तं माता गृहं गतवती एषः कदलीवनं गतवान् सर्वत्र अटितवान् कुत्रापि हनुमान् नासीत् आञ्जनेयः न दृष्टः गृहं प्रति आगत्य मातुः समीपं गतवान् सः महोदयः कर्ता कदलीवने आञ्जनेयः निवसति इति उक्तवान् सः न मया दृष्टः कथमेतत् इति तदानीं मात्रा किमुक्तं स्यात् सामान्यमहिला चेत् तावती बुद्धिः नास्ति वा सा किमपि वदति भवान् किमर्थम् एवं गच्छति इति वदति परन्तु न माता वदति अरे बाबु चिन्ता मास्तु सः रामभक्तः खलु रामकार्यार्थम् अन्यत्र गतवान् स्यात् अनन्तरं कदापि दृश्यते चिन्ता मास्तु इति तेन तत्र लिखति कश्चन कविः एतेन मातुः वाक्येन नरेन्द्रस्य मनसि धर्मस्य उपरि आदरः अभवत् इति अन्यथा कथम् एकवाक्यं स्वीकृत्य सः गतवान् तत्र न दृष्टः माता वदति रामकार्यार्थं गतवान् स्यात् धर्मस्य उपरि आदरः नाम सः यथा कथञ्चित् वदामः सः वदति तस्य बुद्धिः नास्ति श्रोतुं भवतः अपि बुद्धिः नास्ति इत्यादि कथनं न तादृशी माता न भारतीयमहिला इत्युक्ते स तादृशी न
धर्मस्य उपरि गौरवं भवान् एवम् आचरतु। अत एव प्रायशः वदामः आ अम्मा इति, माता प्रथमा गुरुः खलु, मातृदेवो भव इति वदामः। आ अम्मा इत्येव आरम्भं कुर्मः, कारणं धर्मं वदति। एवं जीवनं करोतु, एवं करोतु, एवं करोतु, एवं मा करोतु, एवं करोतु, एवं तिष्ठतु, एतादृशम्। अतः धर्मस्य उपरि अभिमानः अस्ति। वैदिक आचारसम्पन्नः, वेदे विद्यमानविषयः सत्यमदा धर्मञ्चर, स्वाध्यायान् मा प्रमदितव्यं, धर्मान्न प्रवदितव्यं, कुशलान्न प्रवदितव्यं, श्रियादेयं, ह्रियादेयं, भियादेयं, श्रद्धयादेयम् इति वाक्यानि सन्ति, वैदिकवाक्यानि। तथैव आचारविषये अपि तत्र सम्यक् सः आचरणं करोतु। प्रकृतिपरिशीलनदक्षः। आश्चर्यं नाम, आनन्दविषयः नाम, संस्कृत यं कमपि संस्कृतकविं स्पृशामः, तस्य काव्यं पठामः, प्रकृतिं विहाय लेखनं नास्ति एव, सर्वदा नास्ति। प्रकृति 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 आराधना बहूनां तत्र सर्वेपि प्रकृति आराधनं करोति। प्रकृतिः अस्माकम् आवश्यकान् विषयान् ददाति, इच्छान् न पूरीकरोति। एकं विषयं तत्र मनसि स्थापनीयम्। इदानीन्तनबालानां कृते वक्तव्यं, प्रकृतिः अस्माकम् आवश्यकानि ददाति, दातुं शक्नोति, इच्छान् पूरी न करोति, न पूरयति। परन्तु इदानीम् एतद् आवश्यकं तत्र शयनं कर्तुम् आवश्यकं, परन्तु इतोपि अधिकतया वयं किं कुर्वन्तः स्मः, प्रकृतेः नाशनं कुर्वन्तः स्मः। तेन कारणेनैव प्रलयः आगच्छति। परन्तु अस्माकं कवयः प्रत्येकस्मिन् काव्ये, प्रत्येकस्मिन् ग्रन्थे तत्र लिखितवन्तः प्रकृतेः आराधनं करणीयमिति। अतः प्रकृतिपरिशीलनदक्षः, दक्षः नाम समर्थः। मनस्तत्व अभिज्ञः च, मनसि किं विद्यते इति तत् कथं ज्ञातव्यमिति एकेन कविना उक्तं। मनसि अन्तरङ्गे विद्यमानविषयः कथं ज्ञातव्यः इति ज्ञायते वा? आकारैरिङ्गितैर्गत्या चेष्टया भाषणेन च नेत्रवक्त्रविकारैश्च लक्ष्यतेऽन्तर्गतं मनः। मनसि विद्यमानविषयः कथं ज्ञायते इत्युक्ते बै शेप्, आकारेण ज्ञायते। इङ्गितज्ञानम् अस्ति वा नास्ति वा इति पृच्छन्ति। इङ्गितज्ञानम्, इङ्गितम् इति। अन्येषां मनसि किमस्ति, तस्य मनसि किमस्ति इति ज्ञातव्यं, तादृशी बुद्धिः आवश्यकी। आगारै इङ्गिते। गत्या, गति नाम व्यवहारः। चेष्टया, चेष्टया नाम कार्यं करोति खलु सः। उदाहरणतया अस्माकं तत्र पाठशालायां बालकः गृहं प्रति आगच्छति, मौनेन तिष्ठति, कोलाहल, प्रतिदिनमेव पादरक्षान् एवं मा स्थापयति, बैग् भवति, स्यूतम् एवं क्षिपति, कोलाहलं ड्यान्स् करोति, रिमोट् स्वीकृत्य टीवी स्थापयति। एतादृशं वयं पश्यामः। एकस्मिन् दिने सः न करोति, सामान्यम् आगच्छति, पुस्तकानि जागरूकतया स्थापयति, पादप्रक्षालनं करोति, वस्त्रप्रक्षालनं कृत्वा मौनेन तिष्ठति। सपदि माता वा पिता वा किं पृच्छन्ति, अद्य किम् अभवत्? नथिङ्ग्, किमपि न अभवत्, किमपि न अभवत् इति वदति। न किमपि अभवत् वदति, चेष्टा। प्रतिदिनमेव नास्ति खलु, प्रतिदिनं भवान् कोलाहलं करोति, प्रतिदिनं व्यवहारः भिन्नः, अद्य भिन्नः। कारणम् उपाध्यायेन ताडितं स्यात् अथवा परीक्षायां न्यून अङ्काः आगताः स्युः, अथवा मित्रैः सह कोलाहलः जातः स्यात्। अन्यथा एकवारम् एवमेव भवति। एकः तत्र वाहनं अन्यमार्गे चालयन् आसीत्, रक्षकभटः रक्षकभटेन गृहीतः, कोलाहलः अभवत्। सः तत्र पेनाल्टि स्थापितवान्, 500 रूप्यकाणि। एषः गृहं गत्वा भोजनसमये वार्तालापं करोति, अद्यतनकाले रक्षकभटः मूर्खः, दुष्टः, एषः एवं कदापि न उक्तवान्। अद्य किमर्थम् उक्तवान्? एतद् ज्ञायते, किमपि अभवत् ते गृहीतवन्तः वा, सत्यं न? अतः एवमेव। अतः आकारैः इङ्गितैः गत्या चेष्टया भाषणेन च। एवं भवान् रक्षकभटानाम् उपरि अथवा वैद्यस्य समीपं गतवान्, सः किं कृतवान्, वैद्यः लक्षाधिकरूप्यकाणि स्वीकुर्वन्ति, हस्तमपि गृहीत्वा न पश्यन्ति, द्विशतं ददाति, कोपः आगच्छति भाषणेन। तथैव एक्स्प्रेशन्स् आफ् फेस् अण्ड् ऐस्, नेत्र वक्त्र विकारैः भावेन मनसि विद्यमानविषयः ज्ञातुं शक्यते। तादृशी बुद्धिमान् अस्ति एषः। मनस्तत्व अभिज्ञः अपि अस्ति, यराजता प्रकाशते। कुटुम्बव्यवस्थायाम् अस्य समादरः विद्यते।
भारतीयाः इदानीं केवलं भारतदेशे एव न निवसन्ति वयम् इति न वक्तव्यम् अहं तु एकमासानन्तरं गच्छामि एव बहवः भारतीयाः इदानीं विश्वे सर्वत्र विद्यन्ते बहु गौरवः अपि अस्ति आदरः अपि अस्ति भारतीयानां भारतदेशस्य उपरि किमर्थं कुटुम्बव्यवस्था केवलं भारतदेशे एव अस्ति इदानीमपि अस्ति तत्र किञ्चित् प्रमाणेन 20% 30% गतं तत्र प्रभावः विदेशी प्रभावः आगच्छति सः विषयः भिन्नः प्रतिदिनं न शक्यते अथवा एकस्मिन् सप्ताहे एकवारं वा मिलित्वा भोजनं कुर्मः मिलित्वा देवालयं गच्छामः मिलित्वा विवाहार्थं गच्छामः सत्यं न मिलित्वा एकस्मिन्नेव प्रकोष्ठे एकस्मिन्नेव गृहे निवसामः एतादृशकुटुम्बव्यवस्था वर्तते कुटुम्बव्यवस्थायाः उपरि आदरः वर्तते महाकवेरस्य नाटकेषु भासमहाकविना त्रयोदश नाटकानि रचितानि तत् किञ्चित् अनन्तरं 5 निमेषानन्तरम् आगच्छति भरतवाक्यानुसारेण भरतवाक्यमिति अस्ति प्रारम्भे नाटकस्य प्रारम्भे मङ्गलश्लोकः भवति प्रार्थना भवति नान्दी इति वदन्ति तदपि भवति अन्ते किं भवति इत्युक्ते भरतवाक्यम् इति अन्यत्र कुत्रापि नास्ति अन्ये केऽपि न कृतवन्तः भरतवाक्यमिति अस्ति भरतवाक्यं नाम एषः कश्चन राजसिंहः नः प्रशास्तु राजा सम्यक् तत्र कीर्तिं प्राप्नोतु राज्ये विद्यमानप्रजाः सम्यक् जीवनं सुखेन जीवनं यापयतु इत्यादि वाक्यानि एतेन किं ज्ञायते भासस्य राष्ट्रीयभावना नाम राष्ट्रं नाम किम् आन्ध्रराष्ट्रं तमिळ्नाडुराष्ट्रं केरलराष्ट्रम् इति तेलुगुभाषायाम् अथवा प्रादेशिकभाषायां वयं वदामः परन्तु राष्ट्रपतिः नाम देशस्य तर्हि संस्कृतभाषायां राष्ट्रम् इत्युक्ते स्टेट् आर् कण्ट्री राष्ट्रपतिः इति सः सम्पूर्णदेशस्य भवति राष्ट्रपतिः न तु आन्ध्रराष्ट्रस्य वा तमिळ्नाडुराष्ट्रस्य वा केरल चिकागो राष्ट्रस्य वा इण्डियाना राज्यस्य कोलम्बस् इति नास्ति राष्ट्रं नाम सम्पूर्णदेशः राष्ट्रीयभावना वयं वदामः अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम् नारो मैण्डेड् एण्ड् ब्राड् मैण्डेड् नारो मैण्डेड् जनानां किं भवति अहं मम पत्नी मम गृहं मम पुत्रः मम इति भावना भवति अथवा अयं निजः अयं स्वकीयः अयं परकीयः इति भावना भवति परन्तु उदारमनस्काः भवन्ति उदारचरिताः भवन्ति